ओम श्री परमात्मने नमः। श्री गुरुपरंपरास्तवनम्। जयति जयति योगी वासवी नंदनोऽयम्। शृणुत शृणुत सन्त सज्जनोद्धारकोऽयम्। नमत नमत भक्त्या सन्नतानुन्नयन्तम्। वृणुत वृणुत कामं भक्तकल्पद्रुमोऽयम्। अपूर्वकल्पद्रुम एष देवः। व्यासः सदां सद्गदितो मुनीन्द्रः। महादेवपुत्राय हिदं हि नित्यं दत्ते स्वभक्ताय विनैव याञ्चाम्। नौमि वेदसममोघदर्शनं शारदां हरिपदाब्जभक्तिदां। मारुतिं प्रणतसन्मतिप्रदं भारतीं च सुमतिप्रदां शुभां। लक्ष्मीशपादाम्बुजभृङ्गरूपं ज्ञानेन दिव्येन सुखेन पूर्णं। श्रीमध्वसूर्यं निजभक्तमोह तामिस्रनाशं प्रणमामि भक्त्या। ज्ञानादिगुणसम्पन्नान् प्रपन्नापन्निवारकान् यादवेन्द्रगुरून् वन्दे व्यासमध्वार्चनेरदान्। यादवेन्द्रपदाम्बोधि जातचन्द्रान् मुदा भजे। भक्ततापत्रयहरान् केशवेन्द्रान् तपोधनान्। श्रीमदुपेन्द्रपदाम्बुजयुग्मं शान्तिदयामुखसद्गुणपूर्णं। सन्नदशिष्यजनोन्नतिदक्षं नौमि सदानतमङ्गलकारी। श्रीकेशवेन्द्रसच्छिष्यान् रूपौदार्यगुणाम्बुधीन्। यादवेन्द्रान् भजे भक्त्या भक्तोद्धरणतत्परान्। श्रीबादरायणसमर्चनलब्धशुद्ध कल्याणसद्गुणनिधीन् करुणापयोनिधीन्। वन्देन्द्रसिंहपदपङ्कजदर्शनेन सम्प्राप्तशाश्वतसुखान् गुरुराघवेन्द्रान्। देवेन्द्रतीर्थान् निजशिष्यवर्गान् श्रीशाङ्घ्रिभक्तान् निजधर्मयुक्तान्। सन्मार्गगांश्चक्रुरिति प्रसिद्धिं प्रापुर्गुरूंस्तान् प्रणमामि भक्त्या। श्रीमाधवेन्द्रान्नदपारिजातान् सद्भिः समाराधितयोगिवर्यान्। दान्तान् प्रशान्तान् सततं नमामि श्रीव्यासरामार्चनशुद्धसत्त्वान्। भक्त्युपास्तिसरिद्युक्तान् तत्त्वज्ञानमहार्णवान्। ज्ञानीन्द्रान् सततं वन्दे भक्तिज्ञानाप्तये हरेः। व्यासरामपदकञ्जषट्पदान् शान्तिनिर्जितसमस्तकिल्बिषान्। यादवेन्द्र यदि पुङ्गवान् मुदा सन्नमामि परविष्णुभक्तिदान्। उपेन्द्रतीर्थान् समुदारचित्तान् निदान्तशिष्योन्नतिदत्तचित्तान्। उपेन्द्रनित्यार्चनपूतचित्तान् प्रणौमि पाराशरसक्तचित्तान्। राजेन्द्रतीर्थान् यदिवंशचन्द्रान् मुनीन्द्रपाराशररामदासान्। जितेन्द्रियान् सत्यदयादमेतान् वन्दे गुरून्मानितसंयमीन्द्रान्। गुरो भक्त्या हरो भक्तिं प्राप्य निर्मुक्तबन्धनान्। हरौ लीनान् विष्णुतीर्थान् वन्दे सन्नतकन्दरः। सूरीन्द्रतीर्थान् यदि धर्मनिष्ठान् सूरीडितान् सूरिजनेष्ठदातॄन्। प्रपन्नपालान् सततं प्रपद्ये श्रीव्यासरामार्चनबद्धदीक्षान्। सुरगुरुसमबुद्धीन् व्यासरामार्चनेन विगतसकलदोषान् सच्चरित्रान् शुभाङ्गान्। विबुधवर शौण्डान्
विबुधवरदशौण्डान् सज्जनाराधिताङ्ग्रीन् यदिवर विबुधेन्द्रान् सन्दतं सन्नमामि। शीलेन बुद्ध्या वजसाद भक्त्या दमेन शान्त्या च युतान् वरेण्यान् श्रीव्यासरामाङ्घ्रिसरोजभृङ्गान् नमामि भक्त्या सुमतीन्द्रतीर्थान्। श्रीशार्चकान् श्रीवसुधेन्द्रतीर्थान् सुमङ्गलान् सद्गुरुपादभक्तान् भक्तेष्टदान् सच्चरितान् यतीन्द्रान् नमामि पाराशरभक्तवर्यान्। श्रीरघुचन्द्रपराशरपुत्र पूजन तत्पर सद्गुरुवर्यान् भक्तजनेष्टदमङ्गलमूर्तीन् श्रीभुवनेन्द्रयतीन् प्रणमामि। विदिशमुख्यै वरदेशदेवैः सम्पूजिते व्यासरघूत्तमाङ्घ्रि समर्चिषुर्येदि मुदा च भक्त्या वन्दे गुरूंस्तान् वरदेन्द्रतीर्थान्। यत्प्रेक्षणं प्रेक्षकपापनाशनं यद्वन्दनं वन्दकपुण्यपोषणं यत्सेवनं सेवकभक्तिवर्धनं वन्दे सुशीलान् सुकृतीन्द्रसद्गुरून्। गुरुप्रसादात् लभतेऽत्र मानवः हरिप्रसादं तपसापि दुर्लभं। गुरुप्रसादेप्सु सुधीन्द्रसंयमी काशीमठीयो तनुते गुरुस्तवम्। गुरुस्तवमिमं भक्त्या श्रद्धया च पठन् नरः गुरो तदाहरो भक्तिं लभते च शुभां मतिम्। इति श्रीमत्सुधीन्द्रतीर्थपादैः कृतं श्रीगुरुपरम्परास्तवनं सम्पूर्णम्।